श्री वृंदावन बिहारी लाल की जय। आइए हम और आप सभी मिलकर के भागवत जी के प्रथम स्कंद के तृतीय अध्याय में प्रवेश करते हैं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। सूत उवाच जग्रहे पौरुषं रूपं भगवन्महदादिभिः सम्भूतं षोडशकलमादौ लोकसृक्षया यस्यांभसि शयानस्य योगनिद्रां वितन्वतः नाभिहृदाम्बुजादासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तदवै भगवतो रूपं विशुद्धं सत्तमूर्जितं पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतम् सहस्रमूर्धस्रवणाक्षिणा शेकं सहस्रमौल्यं वरत्कुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययम् यस्यांशांसेन सृज्यन्ते देवतिर्यज्ञरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायाश्च रसातलगतां महीम् उद्धरिष्यनुपादत्त यज्ञेशः शौकरं वपुः तृतीयं ऋषिसर्गं च देवर्षि त्वमुपेत्य सः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकला सर्गे नरनारायणाभृशि भूत्वात्मोपशमोपेत मकरोद्दुश्चरं तपः पंचमः कपिलो नाम शुद्धेशः कालविप्लुतं प्रोवाचासुरये सांख्यं तत्त्वग्रामनिर्णयम् षष्ठे अत्रेरपत्यत्वं पृतः प्राप्तो न सूयया आन्वीक्षकी मलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकूत्यां ऋचोर्यज्ञोऽभ्यजायत स यामाद्यैः स्वर्गणैः अपस्वायम्भवान्तरम् अष्टमे मेरुदेव्यां तु नाभिर्जातुरुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रमणमस्कृतम् ऋषिभिर्याचितो भेजे नभुवं पार्थवं वपुः दुग्धे मामोषधिर्विप्रास्तेनायं सौ सत्तमः रूपं स जग्रहे मात्स्यं चाक्षुषो दधि संप्लवे नाभ्यारोप्य महीमय्यामवाद्वैवश्वतं मनुं सुरासुराणामुदधिं मथ्नतां मन्दराचलं दध्रे कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत्सुरानन्यान् मोहयन् स्त्रियः चतुर्दशं नारसिंहं बिभ्रद्येत्येन्द्रमूर्जितं ददार करजैर्वक्ष्यशेरकां कटकद्यथा पंचदशं वामनकं कृत्वा गादध्वरं बलेः पदत्रयं याचमानः प्रत्यादित्सुस्त्रिविष्टवम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृत्वः कुपितो निःक्षत्रान्मकरोन्महीम् ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरुः शाखा दृष्ट्वा पुंसोल्बमेधसः नरदेवत्वमापन्नः सूर्यकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्यान्यर्था परम् एकोनविंशे विंशतमे वृषणसु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् हरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अथासौ युगसन्ध्यायां दस्यु प्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कलिकिर्जगत्पतिः अवताराय संख्येया हरिः सत्त्वनिधिर्द्विजाः यथा विदाशिनः कुल्याः सरसः सहस्रशः रसयो मनवो देवा मनुपुत्रा महौजशः
कलह सर्वे हरेरेव प्रजापतयस्तथा एते चांशकलह पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत्प्रियतो नरः सायं प्रातर्गृह्णन् भक्त्या दुःखग्रामाद्विमुच्यते एतद्रूपं भगवतो यरूपश्चाच्युतात्मनः मायागुणैर्विरचितं महदादिभिरात्मनि यथा नवशि मेघौ घोरेणुर्वा पार्थिवो निले एवं दृष्टरिदृश्यत्वमारोपितमबुद्धिभिः अतः परं यदव्यक्तमव्यूढगुणव्यूहतम् आदृष्टाश्रुतवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रेमे सदसद्रूपे प्रतिषिद्धेषु संविदा आविद्यात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्येषो परता देवी माया वैशारदी मतिः सम्पन्न एवेति विदुर्महिम्नि स्वेमहीयते एवं जन्मानि कर्माणि यकर्तुरजनिश्च च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदं विश्वममोघलीलः सृजत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुरवैति जन्तुकमनीषवूतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाज्ञः स एव धातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अथेह धन्या भगवन्त इत्थं यद्वासुदेवे किल लोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्तयुग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यं स्वस्त्यनं वहत् तदिदं ग्राहयामास सुतमात्मवताम्बरं सर्ववेदेतिहासानां सारं सारं समुद्धृतं स तु संश्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गंगायां परीतं परिमर्षिभिः कृष्णेश्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्कोदनोदितः तत्र कीर्तयतो विप्रा विप्रर्षे भूरिते यशः अहं चाध्यगमं तत्र नविष्टस्तदनुग्रहात् सोऽहं वः श्रावयिष्यामि यथाधीतं यथामति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।